ब्रह्मणोपहारति गजाननमस्तेदाक्षरमङ्गलमहन्निराजनमस्ते घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते रुद्रारूपेभ्यः श्री गायत्री माते निर्वामङ्गलनीराजन दीपम् सद्यो जातं प्रवक्ष्यामि सद्यो जाताय वै नमो नमः भवे भवेनापि भवत्यमाम् भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय बलाय बलप्रणवनाय सर्वभूतगमनाय मनोन्मनाय नमः अघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् बीजानन्तरविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणो ब्रह्मा शिवो मे शिवो घोर